श्रीराम सौमित्रिजटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यम् प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमुद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रिजटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यम् प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमुद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यम् प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमृद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यम् प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमृद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नाम। गुणत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्रग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमृद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्रग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमृद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च। जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमुद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सघ्रन्धभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमुद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सघ्रन्धभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च। जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमुद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च। जपेन्नामत्रयं नित्यं महारोगनिवारणम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्सोत्रनेत्राघ्रिविहीनजन्तो वाक्सोत्रनेत्राघ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीतमुद्भस्मभृताङ्गवाजा पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजा श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय सग्रन्थभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च। जपेन्नामत्रयं नित्यं महारोगनिवारणम्।